सहस्रमस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः नः शृण्वन्नोतिभिः सेदसादनम् ॐ श्रीमहागणपतये नमः। ॐ संयमे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातं च मे सोश्च मे प्रसोश्च मे शीलं च मे लयश्च मृतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे